ओम श्री गणेशाय नमः। ओम भगवते श्री सांब सदाशिवाय नमः। श्री शिव अभिषेक मंत्राः। पयः स्नानम्। ओम पयः पृथिव्यां पय ओखधिखोपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तो मह्यम् कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यतां। भगवते श्री सांब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। दधि स्नानम्। ओम दधिक्रावणो अकारिखं जिष्णो रश्वस्य वाजिनः सुरभिनो मुखा करत्प्रण आयुगुं खितारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यतां। भगवते श्री सांब सदाशिवाय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। घृतस्नानम्। ओम घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतं वस्य धाम अनुक्वधमावह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यं नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यतां। भगवते श्री सांब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। मधुस्नानम्। ओम मधुवातारितायते मधुशरन्ति सिन्धवः माध्वीर्नः सन्तोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुङ्ग्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यतां। भगवते श्री सांब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। शर्करा स्नानम्। ओम अपागुंग्रसमुद्वयसगुं सूर्ये सन्तगुं समाहितम् अपागुंग्रसस्य यो रसस्तम्भो गृह्णाम्युत्तममुपयामगृहीतो सीन्द्राय त्वाजुष्टं गृह्णाम्येखते योनिरिन्द्राय त्वाजुष्टतमम् इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां। भगवते श्री सांब सदाशिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। पंचामृतस्नानम्। ओम पंचनद्यः सरस्वतीमपीयन्ति सस्रोतसः सरस्वती तु पंचधासो देशे भवसरिता पयोदधिघृतं चैव मधु च शर्करान्वितं पंचामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां।
भगवते श्रीसाम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गन्धोदकस्नानम् ॐ अगुंशोनाते अगुंशोः पृच्यतां परुखा परुः गन्धस्ते सोममवतो मदाय रसो अच्युतः। मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गङ्गाजलसमं शुद्धोदकस्नानम् ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः शेताः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजाम अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः। शुद्धं यस्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। महाभिषेकस्नानम् ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुंहेड इमहि असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन् नोदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सद्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधिहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने
मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत न उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड इमहि असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन् नोदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत न उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः
जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुंहेड इमहि असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन् नोदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत न उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखे मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुंहेड इमहि
असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन् नोदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सद्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधिहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत न उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखे मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेड इमहि असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन् नोदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सद्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत
अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत न उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखे मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे इति शिव अभिषेकमन्त्राः श्री सदाशिवार्पणमस्तु।